ॐ भूमिर्भूम्ना द्यौर्वरिणान्तरिक्षम् महित्वा उपस्थे ते देव्यदितेऽग्निमन्नादमन्नाद्यायादधे आयङ्गौः पृश्निरक्रमीदसनन्मातरम् पुनः पितरम् च प्रयन्त्सुवः त्रिगुंशद्धाम विराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्यक्षन्महिषः सुवः यत्त्वा क्रुद्धः परोवपमन्युनागतवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि। ॐ भूमिर्भूम्ना द्यौर्वरिणान्तरिक्षम् महित्वा उपस्थे ते देव्यदितेऽग्निमन्नादमन्नाद्यायादधे आयङ्गौ।